वायुवागासाहति आवरणैरावृते अस्मिन् महत् ब्रह्माण्डतरङ्गमण्डले आधारशक्ति श्रीवराह कूर्मान्ताद्दिष्टदिग्गजोपरि प्रतिष्ठितस्य पातालादिसप्तलोकस्योपरितले प्रतिलोमेन सत्यादिलोकषट्कस्य द्वयोभागे महानालायमानमणिराजराजशेषस्य सहस्रवनमण्डलमण्डिते दिग्गन्तशृङ्गारम्भोत्तम्भिते लोकालोकचलवलयते जम्बूप्लक्षकुशक्रौञ्चसाकसाहमरि सप्तद्वीपैरावृते इन्द्रद्वीपरकसेवतामृगवस्तुनागशून्य गन्धर्वजानभागाख्य नवखण्डमण्डिते महासरोवराकारे पंसर्कोटिविस्तीर्ण भूमण्डले लक्षयोजनविस्तीर्ण जम्बूद्वीपे सुमेरुनिषद हेमकूट हिमाचलानां हरिवर्षकिंपुरुषवर्षयोश्च दक्षिणे सेतुबन्धमलयाचलयोरुत्तरे सहस्रयोजनविस्तृते भरतवर्षे भरतखण्डे प्रजापतिक्षेत्रे दण्डकारण्ये कर्मभूमौ अयोध्यानि गोदावरी भीमनद्यादि महानदीभिश्चरायते समहिमद्विलोकायाः पूर्वभागे समशीतोष्णस्थितिमण्डले समस्तदेवता ब्राह्मण हरिहर गुरुशरणसिन्धो परब्रह्मणानियुक्तस्य सकलजगत्सृष्टुः कारणब्रह्मणः परार्थद्वयजीवनः इदानीम् अनादिविद्यावासय संसारचक्रेऽस्मिन् मनुष्यजन्म प्राप्तोतो मम अनुकोणं కూడా मम मनुष्य जन्म प्राप्त होता अपराध द्वारा श्रीमन्नारायण गंगावाळु ఎవరి గ్రహమండలంలో పుత్రాసేవ శాస్త్రాసానే ఏకైక లైటింగ్ అట్ సైడ్ బ్రహ్మలోక దేవి నామ్నే లోక సంరక్షణార్థం లోక వివాహం కరిష్యే ఓం गादं यज्ञाय गादं यज्ञवदे